पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तु वन्दी। भाषापतिः पठति वासरशुद्धिमारा शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्ल सरसीरुहनारिकेलपूगद्रुमादिसुमनोहर बालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तम पञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केळि सुखाः पठन्ति।